శ్రీవేంకటాచలాధీశం శ్రియాధ్యాసితవక్షసం శ్రితచేతనమందారం శ్రీనివాసమహం భజే. స్వతః ప్రమాణములైనటువంటి వేదములు భగవంతునికి అత్యంత ప్రీతిపాత్రములు. అందుచేత కృష్ణ యజుర్వేదాంతర్గతముగా చతుర్థకాండలో అశ్మన్నూర్జు అనేటువంటి ప్రశ్నలో అశ్వమేధ ప్రకరణం గురించి విశేషంగా వివరించబడింది. అథాషా ఆస్తే దాశుషే వార్యాణి. అశ్వమేధయాగ క్రతువులో ప్రధాన ప్రక్రియ పూర్తి అయిన పిదప అయం ఋత్విక్ సంఘ వరణీయాని ఫలాని యజమానాయ ఆశాస్తే అని అనగా పొందదగినటువంటి ఐహిక సుఖములు యజమానికి చెందాలి అని అద్ధర్య ప్రభృతులు దేవతల యొక్క ఆశీస్సులను పొందింపజేసినట్లుగా ఈ యొక్క పండితులందరూ కూడా ఆ మహాప్రభావమంత్రమైనటువంటి మంత్రములను పఠిస్తూ తద్వారా వెంకటేశ్వర స్వామి వారికి అత్యంత ఆనందమును కలిగింపజేసే విధంగా, అలాగే స్వామివారి యొక్క దివ్య అనుగ్రహము సమస్త భక్తులకు కూడా అభీష్ట సిద్ధిని కలిగించేసే విధంగా ఈనాడు అశ్వన్నూర్జు అనేటువంటి పన్నంలో ఈ యొక్క క్రమవిధితో పన్నాన్ని పారాయణం చేస్తూ ఉన్నాం. శ్రీ గురుభ్యో నమః. హరి ఓం. ఆహుస్తే త్రీణి దివి బంధనాని బంధనాని దిబంధనాని త్రీణి తే ఆహుర్దివి బంధనాని బంధనాని త్రీణి త్రీణ్యప్సు అప్సు త్రీణి అప్స్విత్యపుసు త్రీణ్యంతః అంతః సముద్రే సముద్ర ఇతి సముద్రే ఉదేవ ఇవ మే వరుణః వరుణశ్ఛంసి ఛంస్యర్వన్న అర్వణయత్ర యత్ర తే ఆహుః పరమం పరమం జనిత్రం జనిత్రమితి జనిత్రం ఇమాదే తే వాజిన్నవమార్జనాని అవమార్జనాని మా అవమార్జనానీత్యవమార్జనాని ఇమా శఫానాం సనితుః సనితుర్నిధానా నిధానేతి నిధానా అత్ర తే భద్రాః భద్రారసనాః రసనా అపశ్య భృతస్య యా అభిరక్షంతి గోపాః అభిరక్షంతీత్యభిరక్షంతి గోపా ఇతి గోపాః ఆత్మానందే తే మనసారాత్ ఆరాధజానాం అజానామవః అవో దివా పతయంత
पतङ्गम् पतङ्गमिति पतङ्गम् शिरो अपश्यम् अपश्यम् पथिभिः पथिभिः सुगेभिः पथिभिरिति पथिभिः सुगेभिरेणुभिः सुगेभिरिति सुगेभिः रेणुभिर्जेहमानम् रेणुभिरित्यरेणुभिः जेहमानम् पतत्री पतत्रीति पतत्री अत्रा ते रूपम् रूपमुत्तमम् उत्तममपश्यम् उत्तममित्युत्तमम् अपश्यन् जिगीषमाणम् जिगीषमाणमिषः ईश आपदे पदे गोः गोरिति गोः यदा ते मर्तः मर्तो अनुभोगम् भोगमानड् आनडात् आदित् इद्ग्रसिष्ठः ग्रसिष्ठवोषधीः ओषधीरजीगः अजीगरित्यजीगः अनुत्वा त्वारथः रथो अनुमर्यः मर्यो अर्वन् अर्वन्ननु अनुगावः गावो नो अनुभगः भगः कनीनाम् कनीनामिति कनीनाम् अनुव्रातासः व्रातासस्तव तव सख्यम् सख्यमीयुः ईयुरनु अनुदेवाः देवाममिरे अमिरे वीर्यम् वीर्यन्ते तदिरे हिरण्यशृङ्गो यः हिरण्यशृङ्ग इति हिरण्यशृङ्गः अयो अस्य पादाः पादा मनोजवाः मनोजवा अवरः मनोजवा इति मनः जवाः अवर इन्द्रः इन्द्र आसीत् आसीदित्यासीत् देवा इदस्य अस्य हविरद्यम् हविरद्यमायन् हविरद्यमिति हविः अद्यम् आयनयः यो अर्वन्तम् प्रथमः प्रथमो अध्यतिष्ठत् अध्यतिष्ठदित्यधि अतिष्ठत् ईर्मान्तासस्सिलिकमध्यमासः ईर्मान्तास इतीर्मा अन्तासः सिलिकमध्यमासः सम् सिलिकमध्यमास इति सिलिका मध्यमासः समं शूरणासः शूरणासो दिव्यासः दिव्यासो अत्याः अत्या इत्यत्याः हपुंसा इव श्रेणिशः श्रेणिशो यतन्ते श्रेणिश इति श्रेणिशः यतन्ते यत्
यदाक्षिषुः आक्षिषुर्दिव्यम् दिव्यमज्मम् अज्ममश्वाहा अश्वा इत्यश्वाहा तव शरीरम् शरीरम् पतयिष्णु पतयिष्ण्वन् अर्वन्तव तव चित्तम् चित्तम् वातः वात इव ध्ररीमान् ध्ररीमानि ध्ररीमान् तव शृङ्गाणि शृङ्गाणि विष्ठिता विष्ठिता पुरुत्रा विष्ठिते दिवि स्थिताः पुरुत्रारण्येषु पुरुत्रेति पुरुत्रा अरण्येषु जर्भुराणा जर्भुराणा चरन्ति चरन्तीति चरन्ति उपप्रा प्रागात् अगाच्छसनम् शसनम् वाजी वाज्यर्वा अर्वा देवद्रीचा देवद्रीचा मनसा देवद्रीचेति देवाद्रीचा मनसा दीध्यानः दीध्यान इति दीध्यानः अजः पुरः पुरो नीयते नीयते नाभिः नाभिरस्य अस्यानु अनुपश्चात् पश्चात् कवयः कवयो यन्ति यन्ति रेफाः रेफा इति रेफाः उपप्रा प्रागात् अगात् परमम् परमं यत् यत्सधस्थम् सधस्थमर्वान् सधस्थमिति सधस्थम् अर्वागुम् अच्छा अच्छा पितरम् पितरम् मातरम् मातरम् च चेति च अद्या देवान् देवान् जुष्टतमः जुष्टतमो हि जुष्टतम इति जुष्टतमः हि गम्याः गम्या अथ अथ आशास्ते शास्ते दाशुषे दाशुषे वार्याणि वार्याणि दिवार्याणि मानः नो मित्रः मित्रो वरुणः वरुणो अर्यमा अर्यमायुः आयुरिन्द्रः इन्द्रर्भुक्षाः ऋभुक्षा मरुतः ऋभुक्षा इत्युर्भुक्षाः मरुतः परिख्यन् ख्यन्निति ख्यन् यद्वाजिनः वाजिनो देवजातस्य देवजातस्य सप्तेः देवजातस्येति देवजातस्य सप्तेः प्रवक्ष्यामः प्रवक्ष्यामो विदधे प्रवक्ष्याम इति प्रवक्ष्यामः विदधे वीर्याणि वीर्याणीति वीर्याणि यन्निर्णिजा निर्णिजा रेक्नसा निर्णिजेति निजा रेक्नसा प्रावृतस्य रातिम् गृभीताम् मुखतः मुखतो नयन्तीति नयन्ति सुप्राङ्गजः सुप्राङ्गिति सुप्राङ्ग अजो मेम्यत् विश्वरूपः विश्वरूप इन्द्रापूष्णो विश्वरूप इति विश्वरूपः इन्द्रापूष्णो
इन्द्रापूष्णोरितीन्द्रा पूष्णो प्रियमपि अप्येति येति पाथः पाथ इति पाथः एष छागः छागः पुरः पुरो अश्वेन अश्वेन वाजिना वाजिना पूष्णः पूष्णो भागः भागो नीयते नीयते विश्वदेव्यः विश्वदेव्य इति विश्वदेव्यः अभिप्रियञ्यत् अभिप्रियमित्यभिप्रियम् यत्पुरोडाशम् पुरोडाशमर्वता अर्वता त्वष्टा त्वष्टेत् इदेनम् एनमो सौश्रवसाय जिन्वति जिन्वतीति जिन्वति यद्धविष्यम् हविष्यमृतुषः ऋतुषो देवयानम् ऋतुष इत्यऋतुषः देवयानन्त्रिः देवयानमिति देवयानम् त्रिर्मानुषाः मानुषाः पर्यश्वम् अश्वन्नयन्ति नयन्तीति नयन्ति अत्र पूष्णः पूष्णः प्रथमः प्रथमो भागः भागयेति येति यज्ञम् यज्ञम् देवेभ्यः देवेभ्यः प्रतिवेदयन् प्रतिवेदयन्नजः प्रतिवेदयन्निति प्रतिवेदयन् अज इत्यजः होताध्वर्युः अध्वर्युरावयाः आवया अग्निमिन्धः आवया इत्यावयाः अग्निमिन्धो ग्रावग्राभः अग्निमिन्ध इत्यग्निम् इन्धः ग्रावग्राभ उत ग्रावग्राभ इति ग्रावग्राभः उत शग्रस्ता शग्रस्ता सुविप्रः सुविप्र इति सुविप्रः तेन यज्ञेन यज्ञेन स्वरं कृतेन स्विष्टेन स्वरं कृतेनेति सुअलङ्कृतेन स्विष्टेन भक्षणा स्विष्टेनेति सुइष्टेन भक्षणा आपृणध्वम् पृणध्वमिति पृणध्वम् यूपव्रस्का उत यूपव्रस्का इति यूपव्रस्काः उत ये यूपवाहाः यूपवाहाश्च शालम् यूपवाहा इति यूपवाहाः च शालय्ये ये अश्वयूपाय अश्वयूपाय तक्षति अश्वयूपायेत्यश्वयूपाय तक्षतीति तक्षति ये च चार्वते अर्वते पचनम् पचनगो संभरन्ति संभरन्त्युतो संभरन्तीति संभरन्ति उतो देशाम् उतो इत्युतो श्रेयःकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।